नमः संस्कृताय। प्रिय संस्कृत मित्राणि, संस्कृत सेवा में आप सभी का स्वागत है। आज हम भारवी प्रणीत कृतार्जुनीयम प्रथम सर्ग का वाचन करेंगे। तो आइए हम लोग वाचन करते हैं। श्रियः कुरूणामधिपस्य पालनी प्रजासु वृत्तिं यमयुङ्क्त वेदितुं सवर्णलिङ्गी विदितः समाययौ युधिष्ठिरं द्वैतवने वनेचरः कृतप्रणामस्य महीमहीभुजे जितां सपत्नेन निवेदयिष्यतः न विव्यथेतस्य मनो न हि प्रियं प्रवक्तुमिच्छन्ति मृषा हितैषिणः द्विषां विघाताय विधातुमिच्छतो रहस्यनुज्ञाम् अधिगम्य भूभृतः ससौष्ठवौदार्य विशेषशालिनी विनिश्चितार्थामिति वाचमाददे क्रियासु युक्तैर्न प्रचारचक्षुषो न वञ्चनीयाः प्रभवोऽनुजीविभिः अतोऽर्हशिक्षन्तुमसाधु साधु वा हितं मनोहारि च दुर्लभं वचः सखिं सखा साधुन शास्त्रियोधिपम् हितान्नयः संशृणुते सखिं प्रभुः सदानुकूलेषु हि कुर्वते रतिं नृपेष्वमात्येषु च सर्वसम्पदः निसर्गदुर्बोधमबोधविप्लवाः क्व भूपतीनां चरितं क्व जन्तवः तवानुभावोऽयमवेदयन्मया निगूढतत्त्वं नैवर्त्म विद्विषाम् विशङ्कमानो भवतः पराभवम् नृपासनस्थोऽपि वनाधिवासिनः दुरोदरच्छद्मजितां समीहते नयेन जेतुं जगतिं सुयोधनः तथापि जिह्मः सभवज्जिगीषया तनोति शुभ्रं गुणसम्पदायशः समुन्नयन् भूतिमनार्यसङ्गमात् वरं विरोधोऽपि समं महात्मभिः कृतार्षड्वर्गजयेन मानवीम् अगम्य रूपां पदवीं प्रपत्सुना विभाज्य नक्तं दिवमस्ततन्द्रिणा वितन्यते तेन नयेन पौरुषं सखीनिव प्रेतयुजोऽनुजीविनः समानमानान् सुहृदश्च बन्धुभिः ससन्ततं दर्शयते गतस्मयः कृताधिपत्यामिव साधुबन्धुताम् अशक्तमाराधयतो यथा यथं विभाज्य भक्त्या समपक्षपातया गुणानुरागादिवसख्यमीवा न बाधते स्य त्रिगणः परस्परम् निरत्ययं दाम न दानवर्जितं न भूरिदानं विरह्य सत्क्रियां प्रवर्तते तास्य विशेषशालिनी गुणानुरोधेन विना न सत्क्रिया वसो निवाञ्छन्न वसी न मन्युना स्वधर्म इत्येव निवृत्तकारणः गुरूपदिष्टेन रिपौ सुतेऽपि वा निहन्ति दण्डेन सधर्म विप्लवम् विधाय रक्षान् परितः परेतरान् असङ्किताकारमुपैति सङ्कितः क्रियापवर्गेष्वनुजीवसात्कृता कृतज्ञताम् अस्य वदन्ति सम्पदः अनारतं तेन पदेषु लम्भिता विभज्य सम्यग् विनियोग सत्क्रिया फलन्त्युपायाः परिबृंहितायति उपेत्य संघर्षमिवार्थ संपदः
अनेकराजन्यरथाश्वसङ्कुलम् तदीयमास्थाननिकेतनाजिरम् नयत्ययुग्माच्छदगन्धिरार्द्रताम् भृशं निपोपायनदन्तिनां मदः सुखेन लभ्या ददतः कृषिबलैः अकृष्टपच्या इव सस्य सम्पदः वितन्वति क्षेममदेव मातृका चिराय तस्मिन् कुरवश्चका सती उदारकीर्ते हृदयं दयावतः प्रशान्तबाधं दिशतोभिरक्षया स्वयं प्रदुग्धेस्य गुणैरुपस्नुता वसोपमानस्य वसो निमेदनी महौजसो मानधनार्जिता धनुर्भृता संयतिलब्धकीर्तयः न संहतास्तास्य न भिन्नवृत्तयः प्रियाणि वाञ्छन्त्यशुभिः समीहितुम् महीभृतां सचरितैश्वरैः क्रिया सवेदनिशेषमशेषितक्रियः महोदयैस्तस्य हितानुबन्धुभिः प्रतीयते धातुरिवेहितं फलैः न तेन सज्यं क्वचिदुद्यतं धनुः कृतं न वा कोपविजह्नमाननम् गुणानुरागेण शिरोभिरुह्यते नराधिपैर्माल्यमिवास्य शासनम् सयौवराज्ये नवयौवनोद्धतं निधाय दुःशासनमिद्धशासनः मखेष्वखिन्नो नुमतः पुरोधशा धिनोति हव्येन हिरण्यरेतसम् प्रलीनभूपालमपि स्थिरायति प्रशासदा वारिधिमण्डलं भुवः सचिन्तयत्येव भियस्त्वदिश्यति अहो दुरन्ता बलवद्विरोधिता कथा प्रसङ्गेन जनैरुदाहृता अनुस्मृता खण्डलसूनुविक्रमः तवाभिधानाद् व्यथते न ताननः सदुःसहान्मन्त्रपदादिवोर्गः तदा सुकर्तुं त्वयि जिह्म उद्यते विधेयतां तत्र विधेयमुत्तरम् परप्रणीतानि वचांसि चिन्वतां प्रवृत्तिसाराः खलु मादृशां गिरः इति रयित्वा गिरमात्तसत्क्रिये गतेऽधपत्यौ वनसन्निवासिनां प्रविश्य कृष्णा सदनं महीभुजा तदा चक्षेऽनुजसन्निधौ वचः निशम्य सिद्धिं दुषितामपाकृति ततस्ततस्त्या विनुयन्तुमक्षमा नृपस्य मन्यो व्यवसाय दीपनी उदाजहार द्रुपदात्मजा गिरः भवादृशेषु प्रमदाजनोदितं भवत्यधिक्षेप इवानुशासनम् तथापि वक्तुं व्यवसाययन्ति मां निरस्तनारी समयाधुराधयः अखण्डमाखण्डलतुल्यधामभिः चिरं धृता भूपतिभिः स्ववंशजैः त्वयात्महस्तेन महीमदच्युता मतङ्गजेन स्रगिवापवर्जिता व्रजन्ति ते मूढधियः पराभवम् भवन्ति माया विश्वेन मायिनः प्रविश्य हि घ्नन्ति सठास्तथा विधान् असंवृताङ्गान् इशिता इवेशवः गुणानुरक्ताम् अनुरक्तसाधनः कुलाभिमानी कुलजाम्नराधिपः परैस्त्वदन्यः क इवापहारयेत् मनोरमाम् आत्मवधूमिव श्रियम् भवन्तमेतर्हि मनस्वि गर्हिते विवर्तमानं नरदेव वर्त्मनि
कथं न मन्योर्ज्वलयत्युदीरितः समे तरुंसोष्कमिवाग्निरुच्छिखः अबन्धकोपस्य विहन्तुरापदां भवन्ति वस्याः स्वयमेव देहिनः अमनुष्यशून्येन जनस्य जन्तुना न जातहार्देन न विद्विषादरः परिभ्रमन् लोहितचन्दनोचितः पदातिरन्तर्गिरिरेणुरोषितः महारथः सत्यधनस्य मानसम् दुनोति नो कच्चिदयमृकोदरः विजेत्य यः प्राज्यमयच्छदुत्तरान् कुरु न कुप्यं वसुवासवोपमः सबल्कवांसांसि तवाधुना हरन् करोति मन्युं न कथं धनञ्जयः वनान्तशय्या कठिनीत्यताकृति कचाचितो वेश्वगिवा गजौ गजौ कथं त्वमेतौ धृतिसंयमौ यमौ विलोकयन्नोत्साहसेन बाधितुम् इमामहं वेद न तावकीं धियं विचित्ररूपाः खलु चित्तवृत्तयः विचिन्तयन्त्या भवदापदं परां रुजन्ति चेतः प्रसभं ममाधयः पुराधिरूढः शयनं महाधनं विबोध्यशेयः स्तुतिगीतमङ्गलैः अदभ्रदर्भाम् अधिशय्यशास्थलीं जासि निद्राम् असि वैः शिवारुतैः पुरोपनीतं नृपरामणीयकं द्विजातिशेषेण यदेतदन्धसा तदद्यते वन्यफलः सिनापरम् परैति कार्श्यं यशसा समं वपुः अनारतं यौ मणिपीठसायिनौ अरञ्जयद्राजशिरः स्रजां रजः निषेधतस्तौ चरणौ वनेषु ते मृगद्विजालूनशिखेषु बर्हिषां द्विषन्निमित्ता यदियं दशा ततः समूलमुन्मूलयतीव मे मनः परैर्पर्यासितवीर्यसम्पदां पराभवोऽप्योत्सव एव मानिनां विहाय शान्तिं नृपधाम तत्पुनः प्रसीद सन्धेहि वधाय विद्विषाम् व्रजन्ति शत्रून् वधूय निःस्पृहाः समेन सिद्धिं मुनयो न भूभृतः पुरः शराधामवतां यशोधना सुदुःसहं प्राप्य निकारमीदृशम् भवादशाश्चेद् अधिकुर्वते रतिम् निराश्रया हता मनस्विता अथ क्षमामेव निरस्तविक्रमः चिराय पर्येषि सुखस्य साधनं विहाय लक्ष्मीपतिलक्ष्मकार्मुकं जटाधरः सन् जुहुधीह पावकम् न समय परिरक्षणं क्षमं ते निकिति परेषु परेषु भूरिधाम्नः अरिषु हि विजयार्थिनः क्षितेशा विदधति सोपाधिसन्धिदूषणानि विधि समय नियोगाद्दीप्त संहार जिहिमम् शिथुलवशुमगाधे मग्नमापत्य योधौ रिपुतिमिरमुदस्योदीयमानं दिनादौ दिनकृतमिव लक्ष्मीस्त्वां समभ्येतु भूयः।